Om. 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 ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदान्त विद्यास्थानेभ्य एव च ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। पाराशर्यवचः सरोजममलम् गीतार्थगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयात् भारत पङ्कजं कलिमलप्रध्वंसि न श्रेयसे। धर्मशास्त्रमिदं पुण्यम् अर्थशास्त्रमिदं परम् मोक्षशास्त्रमिदं प्रोक्तम् व्यासेनामितबुद्धिना भारतं सर्वशास्त्राणाम् उत्तमं भरतर्षभ सम्प्रत्याचक्ष्यते चेदम् तथा श्रोष्यन्ति चापरे। Pranams to the Lord. Pranams to all the Mahatmas in tonight's Mahabharat session. After 2 months and 2 days, finally, we've got a chance to hold this greatest scripture in our hand. One scripture we do have, nothing more in life is needed. And there are so many vighnas for such great work to be accomplished. It's not an ordinary thing that we are targeting. And that's what it shows. The attendance is also poor. We also come after many days, and there are several reasons there will be why the vighnas happen. May Lord give us strength to complete this with lesser obstacles. Okay. So we are still doing our Adi Parva only. We have finished first 64 chapters. Tonight we start with 65. Okay. Lalitama, we'll alternate between both of you for 10 verses. First 10 verses. So now it is Sambhava Parva happening in Adi Parva. And the narration of the race of Aditya, etc. will come over here. Longer chapter. We'll try to complete the chapter today. Vaishampayana Uvacha. वैशम्पायन उवाच अथ नारायणेनेन अथ नारायणेनेन्द्रश्चकार सह संविदम् अथ नारायणेनेन्द्रश्चकार नारायणेनेन्द्रश्चकार णेनेन्द्र नारायणेन्द्र अथ नारायणेनेन्द्रश्चकार सह संविदम् नारायणेन इन्द्र अथ नारायणेनेन्द्रश्चकार सह संविदम् अवर्ततुं महीं स्वर्गात् अवतर्तुं महीं स्वर्गात् अवतर्तुं महीं स्वर्गात्. Third ending, then starting. अंशतः सहितः सुरैः अंशतः सहितः सुरैः. Go ahead, read. वैशम्पायन उवाच अथ नारायणेनेन्द्रश्चकार सह संविदम् अवतर्तुं महीं स्वर्गात् अंशतः सहितः सुरैः. Vaishampayana said, thereupon Hari held a consultation with Indra
regarding his incarnation on earth with all the celestials according to their respective paths. वैशम्पायन उवाच अथ नारायणेनेन्द्रश्चकार सह संविदम् अवतर्तुम् महीं स्वर्गात् अंशतः सहितः सुरैः आदिश्य च स्वयं शक्रः आदिश्य च स्वयं शक्रः सर्वानेव दिवौकसः सर्वानेव दिवौकसः निर्जगाम पुनस्तस्मात् निर्जगाम पुनस्तस्मात् क्षयान्नारायणस्य च क्षयन्नारायणस्य आकिमात्रा क्षयान् आकिमात्रा क्षयान्नारायणस्य आदिश्य च स्वयं शक्रः सर्वो नेव दिवौकसः निर्जगाम सर्वानेव सर्वानेव दिवौकसः निर्जगाम पुनस्तस्मात् क्षयन्नारायणस्य Kshayan, not Kshayan, Kshayan. Aki matra is there. And Kshayan I am reading. Oh, is it? Then I'm hearing it wrong. I'm hearing Kshayan. Okay, sorry. Shall I do it again? No, that's fine. Sorry, I probably heard it wrong. Having then ordered the celestials, Indra returned from the abode of Hari. Adishya cha swayam shakraha sarvaneva divaukasaha nirjagama punastasmat क्षयान् नारायणस्य ते मरारिविनाशाय सर्वलोकहिताय च अवतेरुः क्रमेणैव स्वर्गादिवौकसः महीं स्वर्गादिवौकसः ते मरारि विनाशाय सर्वलोकहिताय च अवतेर् क्रमेणैव महीं स्वर्गादिवौकसः. But dwellers of heaven then, one after the other, took birth on earth for the destruction of the asuras and for the welfare of the three worlds. ते मरारि विनाशाय सर्वलोकहिताय च अवतेरुः क्रमेणैव महीं स्वर्गादिवौकसः ततो ब्रह्मार्षिवंशेषु पार्थिवर्षिकुलेषु च जग्निरे राजशार्दूल आकामन्दिवौकसः यथा कामन्दिवौकसः ततो ब्रह्मार्षि वंशेषु पार्थिवर्षिकुलेषु च जग्निरे राजशार्दूल यथा कामन्दिवौकसः. Best of kings, the celestials, as each preferred, took birth in the races of Brahmarshis and Rajarshis. Tato Brahmarshi Vamsheshu Parthivarshikuleषु च Jadnire Rajashardula Yatha Kamandivaukasah Danavan Rakshasamschaiva Dharvan Pannagamstatha गन्धर्वान् पन्नगांस्तथा पुरुषादानि चान्यानि जघ्नुः सत्त्वान्यनेकशः दानवान् राक्षसांश्चैव गन्धर्वान् पन्नगांस्तथा पुरुषादानि चान्यानि
पुरुषादानि चान्यानि जघ्नुः सात्वान्यनेकशः Vani, not sa. That's why you were not getting it. So, no, पुरुषादानि च which one no aki matara. Satvanyane, पुरुषादानि चान्यानि जघ्नुः सत्त्वान्यनेकशः They killed the Danavas, Rakshasas, Gandharvas, Nagas, and other cannibals and creatures. Danavan Rakshasam Gandharvan Pannagams Tatha Purushadani Chanyani Jagnu Satvanyane Kashaha Danava Rakshasashchaiva दानवा राक्षसाश्चैव Gandharva Pannagas Tatha गन्धर्वाः पन्नगास्तथा Natan Balasthan Balyepi न तान् बलस्थान् बाल्येऽपि Jagnurбharatasattama जघ्नुर्भरतसत्तम दानव दानव दानवा राक्षसाश्चैव गन्धर्वाः पन्नगास्तथा न तान् बलस्थान् बाल्येऽपि जघ्नुर्भरतसत्तम Oh, best of the Bharata race, the Danavas, Rakshasas, Gandharvas, and Nagas could not kill the Celestials even in their infancy, so strong were they. Danava Rakshasashchaiva Gandharva Pannagas tatha Natan Balasthan Balyepi Jagnur Bharata Sattama Janame Jaya Uvacha जनमेजय उवाच देवदानवसङ्घानाम् देवदानवसङ्घानां गन्धर्वाप्सरसान् तथा गन्धर्वाप्सरसां तथा मानवानां च सर्वेषाम् मानवानां च सर्वेषां हा वै यक्षरक्षसाम् तथा वै यक्षरक्षसां श्रोतुमिच्छामि तत्त्वेन श्रोतुमिच्छामि तत्त्वेन भवं कृत्स्नमादितः सम्भवं कृत्स्नमादितः प्राणिनां चैव सर्वेषाम् प्राणिनां चैव सर्वेषां भवं वक्तुमर्हसि सम्भवं वक्तुमर्हसि जनमेजय उवाच देवदानवसङ्घानां गन्धर्वाप्सरसां तथा मानवानां च सर्वेषां तथा वै यक्षरक्षसां श्रोतुमिच्छामि तत्त्वेन सम्भवं कृत्स्नमादितः प्राणिनां चैव सर्वेषां सम्भवं वक्तुमर्हसि Janamejaya said, I desire to hear the accounts of the births of the Devas, Danavas, Gandharvas, Apsaras, Manavas, Yakshas, and Rakshasas from their beginning. Therefore, you should tell me all about the births of creatures. Janamejaya Uvacha Devadanavasanghaना Gandharvapsarasan तथा मानवानां च सर्वेषां तथा वै यक्षरक्षसां श्रोतुमिच्छामि तत्त्वेन सम्भवं कृत्स्नमादितः प्राणिनां चैव सर्वेषां सम्भवं वक्तुमर्हसि. Do two together and you can finish your turn, first turn. Vaishampayana Uvacha वैशम्पायन उवाच तते कथयिष्यामि हन्तते कथयिष्यामि नमस्कृत्य स्वयं भुवे नमस्कृत्य स्वयं भुवे सुरादीनामहं सम्यक् सुरादीनामहं सम्यक् लोकानां प्रभवाप्ययम् लोकानां प्रभवाप्ययम् ब्रह्मणो मानसाः पुत्राः ब्रह्मणो मानसाः पुत्राः विदिता षण्महर्षयः विदिता षण्महर्षयः
मरीचिरत्र्यङ्गिरसौ परीचिरत्रयङ्गिरसौ मरीचिरत्र्य परीचिरत् परीचिरत्रियङ्गिरसौ is full. So मरीचिरत्र्यङ्गी परीचिरत्रियङ्गिरसौ पुलस्त्यः पुलः क्रतुः पुलस्त्यः पुलः क्रतुः वैशम्पायन उवाच हन्त ते कथयिष्यामि नमस्कृत्य स्वयं भुवे सुरादीनामहं सम्यक् लोकानां प्रभवाप्ययम् ब्रह्मणो मानसः पुत्राः विदिता षण्महर्षयः मरीचिरत्रियङ्गिरसौ पुलस्त्यः पुलः क्रतुः. Vaishampayan said, bowing down my head to the self-created, I shall narrate to you in detail the origin of the celestials and of all creatures. Brahma had 6 mind-born sons, created out of his mind, namely Marichi, Atri, Angirasa, Pulastya, Pulaha, and Kratu. Vaishampayana Uvacha, Hantate Kathayishyami. Oh, didn't I say? Yeah. Hantate Kathayishyami. Namaskritya Swayam Bhuve. Suradinamaham Samyak. Lokanam Prabhavapyayam. Brahmano Manasah Putraha. Vidita Shanmaharshayah. Marichiratriangirasau. Pulastyah Pulaha Kratuhu. Radha Krishnanji, for next 10 verses. मरीचिः कश्यपः पुत्रः मरीचैः कश्यपः पुत्रः कश्यपात्तु इमाः प्रजाः कश्यपात्तु इमाः प्रजाः जज्ञिरे महाभागा प्रजज्ञिरे महाभागा दक्षकन्यास्त्रयोदश दक्षकन्यास्त्रयोदश मरीचैः कश्यपः पुत्रः कश्यपात्तु इमाः प्रजाः प्रजज्ञिरे महाभागा दक्षकन्यास्त्रयोदश. Marichi had a son named Kashyapa, and from Kashyapa have sprung all creatures. Daksha begot 13 illustrious daughters. Maricheh Kashyapah putraha Kashyapattu imah prajaha prajadnire mahabhaga Dakshakanyasтрayodasha Aditirditirdanuh kala. अदितिर्दिदिर्दनुः धनुः काला धनायुः सिंहिका तथा धनायुः सिंहिका तथा क्रोधा प्राधा च विश्वा च क्रोधा प्राधा च विश्वा च विनता कपिला मुनिः विनता कपिला मुनिः कद्रूश्च मनुजव्याघ्र कद्रूश्च मनुजव्याघ्र दक्षकन्यैव भारत दक्षकन्यैव भारत एतासां वीर्यसम्पन्नम् एतासां वीर्यसम्पन्नम् पुत्रपौत्रमनन्तकम् पुत्रपौत्रमनन्दकम् अदितिर्दिदिर्दनुः काला धनायुः सिंहिका यत्तथा क्रोधा प्राधा च विश्वा च विनता कपिला मुनिः कद्रूश्च मनुजव्याघ्र दक्षकन्यैव भारत एतासां वीर्यसम्पन्नम् पुत्रपौत्रमनन्तकम्. Now the names of those 13 daughters. Marichi had one son Kashyap, from which everybody came, and 13 daughters. Those names are there. O best of the kings, the daughters of Daksha were Aditi, Diti, Danu, Kala, Danayu, Simhika, Krodha, Pradha, Vishwa, Vinata, Kapila, Muni, and Kadru. The sons and grandsons of these daughters, all of exceeding prowess, were infinite in number.
अदितेर्दितेर्दनुः काला दनायुः सिंहिका तथा क्रोधा प्राधा च विश्वा च विनता कपिला मुनिः कद्रूश्च मनुजव्याघ्र दक्षकन्यैव भारत एतासां वीर्यसम्पन्नं पुत्रपौत्रमनन्तकम् अदित्यान् द्वादशादित्याः आदित्यां द्वादशादित्याः सम्भूता भुवनेश्वराः सम्भूता भुवनेश्वराः ये राजानमात् ये राजन्नामतस्तान् ये ये राजन्नामदस्तान् ये राजन्नामतस्तान् करेक्ट या ये राजन्नामदस् is it तस्तान् Madastan? no ये राजन्नामतस्तान् राजन् नाम नेम्स Yeah. Tas ये राजन्नाम तस्ता तस्तान् न तान् yeah. Tastan. Yeah. या ते कीर्तयिष्यामि भारत ते कीर्तयिष्यामि भारत 1 minute ये राजनामतस्तान् ते कीर्तयिष्यामि भारत so they also should come in that ते राजन् Yeah. ते राजन्नामतस्तांस्ते then Yeah. कीर्तयिष्यामि भारत then only it will happen 8 Yeah. 8 sorry they will so we are not breaking over there the sounds they will happen like that thank you for mentioning yeah ये राजन्ना ये राजन्नामदस्तास्ते कीर्तयिष्यामि भारत correct yes आदित्यां द्वादशादित्याः सम्भूता भुवनेश्वराः ये राजन्नामदस्तास्ते कीर्तयिष्यामि भारत ये राजननामतस्तांस्ते अनुस्वारा is there oh ये descendant राजनामदस्तांस्ते correct कीर्तयिष्यामि भारत correct O descendant of Bharata race, from Aditi were born the 12 Adityas who were all lords of the universe. I shall now mention them to you according to their names. Adityam Dvadashadityaha Sambhuta Bhuvaneshwaraha Ye Rajannamatasthamste Kirtayishyami Bharata because ja is a rasva swara and double na is a kanjang. So ja should have a pressure, then we will fit the tune. Ye rajannam, ye rajannamatas, rajanna, janna should happen. Then the tune is there. Tune is fitting. And tastam se. Okay. Dhata mitroryama shakraha. दादा मित्रोर्यमा शक्रः वरुणस्त्वंश एव च वरुणस्त्वंश एव च खगो विवस्वान् पूषा च भगो विवस्वान् पूषा च सविता दशमस्तथा सविदा दशमस्तथा दादा एकादशस्तथा त्वष्टा एकादशस्तथा त्वष्टा द्वादशो विष्णुरुच्यते द्वादशो विष्णुरुच्यते जघन्यजस्तु सर्वेष जघन्यजस्तु सर्वेषाम् जघन्यजस्तु सर्वेषाम् आदित्यानां गुणाधिकः आदित्यानां गुणाधिकः दादा मित्रोर्यमा शक्रः वरुणस्त्वंश एव च भगो विवस्वान् पूषा च
सविदा दशमस्तथा एकादशस्तथा त्वष्टा द्वादशो विष्णुरुच्यते अखन्यजस्तु सर्वेषाम् आदित्यानां गुणाधिकः. Correct. So now 12, huh? They were Dhata, Mitra, Aryama, Shakra, Varuna, Amsha, Bhaga, Vivaswan, Usha, Savita, 10 over here. And then the 11th was Twashtri and the 12th was Vishnu. So 12 Adityas. And the youngest, however, was the best in merit. Who? Vishnu. So sons of Aditi. Yeah. 12 sons of Aditi. Okay. Dhata mitroryama shakraha varunastvamsha eva cha bhago vivasvan pusha cha savita dashamastatha ekadashastatha tvashta dvadasho vishnuruchyate जघन्यजस्तु सर्वेषाम् आदित्यानां गुणाधिकः एक एव दितेः पुत्रः एक एव दितेः पुत्रः हिरण्यकशिपुः स्मृतः हिरण्यकशिपुः स्मृतः नाम्नाख्यातास्तु तस्येमे नाम्नाख्यातास्तु तस्येमे पञ्चपुत्रा महात्मनः पञ्चपुत्रा महात्मनः हम्म, एक एव दितेः पुत्रः हिरण्यकशिपुः स्मृतः नाम्नाख्यातास्तु तस्येमे पञ्चपुत्रा महात्मनः. correct. So Diti had only one son named Hiranyakashipu, and the illustrious Hiranyakashipu had 5 sons, famous all over the world. एक एव दितेः पुत्रः हिरण्यकशिपुः स्मृतः नाम्ना ख्यातास्तु तस्येमे पञ्चपुत्रा महात्मनः. And do next 3 together for finishing your quota. प्रह्लादः पूर्वजस्तेषाम् प्रह्लादः पूर्वजस्तेषाम् संह संह्लादस्तदनन्तरम् संह्लादस्तदनन्तरम् अनुह्लादस्तृतीयोऽभूत् अनुह्लादस्तृतीयोऽभूत् तस्माच्च शिबिबाष्कलौ अस्माच्च शिबिबाष्कलौ. तस्मात् Sorry. तस्मात् तस्माच्च शिबिबाष्कलौ प्रह्लादस्य 3 पुत्राः प्रह्लादस्य 3 पुत्राः ख्याता सर्वत्र भारत ख्याताः सर्वत्र भारत विरोचनश्च कुम्भश्च विरोचनश्च कुम्भश्च निकुम्भश्चेति भारत निगुम्भश्चेदि भारत विरोचनस्य पुत्रोऽभूत् विरोचनस्य पुत्रोऽभूत् बलिरेकः प्रतापवान् बलिरेकः प्रतापवान् बलेश्च प्रथितः पुत्रः बलेश्च प्रतितः पुत्रः बाणो नाम महासुरः बाणो नाम महासुरः प्रह्लादः पूर्वजस्तेषां संह्लादस्तदनन्तरम् अनुह्लादस्तृतीयोऽभूत् तस्माच्च शिबिपाष्कलौ. प्रह्लादस्य 3 पुत्राः ख्याताः सर्वत्र भारत विरोचनश्च कुम्भश्च निगुम्भश्चेदि भारत विरोचनस्य पुत्रोऽभूत्
बलिरेगः प्रतापवान् बलेश्च प्रतितः पुत्रः बाणो नाम महासुरः. Aditi had one son named Hiranyakashipu. Hiranyakashipu had 5 sons. The eldest was Prahlada, and the next was Sanlada. Third was Anullada. Fourth was Shibi, and the fifth, the youngest, was Bashkala. O descendant of Bharataris, it is known everywhere that Prahlada had 3 sons, namely Virochana, Kumbha, and Nikumbha. And Virochana's son was great, powerful Bali, and the son of Bali was great Asura Bana. So somewhere in the margin later, you just put one order, who came from who came from who, so that we may not get a chance to read Mahabharata again in our lifetime. In that note is there, then when we refer, we want that note we will see first. Otherwise, to search from the verses and the meaning is becoming difficult. So one note in the margin should come. प्रह्लादः पूर्वजस्तेषां संह्लादस्तदनन्तरम् अनुह्लादस्तृतीयो भूत् तस्माच्च शिबिबाष्कलौ प्रह्लादस्य त्रयः पुत्राः ख्याताः सर्वत्र भारत विरोचनश्च कुम्भश्च निकुम्भश्चेति भारत विरोचनस्य पुत्रो भूत् बलिरेकः प्रतापवान् बलेश्च प्रथितः पुत्रः बाणो नाम महासुरः. Next in Lalitama. Katrima, if you are still searching, we are in chapter 65. I'm not sure whether you are searching. And Yeah, I'm searching. Sorry. I realized it. So it is chapter 65. We have finished first 20 verses. Once you get it, you can open your cap. I knew that because normally you will not keep your this close. I felt that you are not. So 20 verses in chapter 65 are over. Okay. Adi Parva, right? Yes. First Parva. We have not yet finished any of the Parvas yet. Thank you, Ma. Thank you. रुद्रस्यानुचर श्रीमान् रुद्रस्यानुचर श्रीमान् महाकालेति यं विदुः महाकालेति यं विदुः 34 पुत्राः 34 पुत्राः ख्याता सर्वत्र भारत ख्याताः सर्वत्र भारत रुद्रस्यानुचर श्रीमान् महाकालेति यं विदुः 34 पुत्राः ख्याताः सर्वत्र भारत. So Hiranyakashipu's son Prahlada's 3 sons, Virochan, Kumbha, Nikumbha, and this Virochana's son Bali, and this Bali's son Bana, and this Bana was blessed with great fortune. He was follower of Rudra and was also known by the name of Mahakala. Rudrasyanuchara Shriman Mahakaleti Yam Viduhu 34 putraha Khyata Sarvatra Bharata. Till 26 do all together. Tesham Prathamajo Raja. Tesham Prathamajo Raja. Viprachittir Mahayashaha. Viprachittir Mahayashaha. Shambaro Namuchischaiva. Shambaro Namuchischaiva. Uloma Cheti Vishrutaha. Uloma Cheti Vishrutaha. Asiloma Chakeshi cha. Asiloma Chakeshi cha. Durjayaschaiva Danavaha. Durjayaschaiva Danavaha. Ayashira Ashvashira. Ayashira Ashvashira. Ashvashankuscha Viryavan. Ashvashankuscha Viryavan. Tatha Gagana Murdha cha. Tatha Gagana Murdha cha. Vegavan Ketumanscha saha. Vegavan Ketumanscha saha.
स्वर्भानुरश्वोऽश्वपतिः स्वर्भानुस्वरो स्वपतिः स्वर्भानुरश्वोऽश्वपतिः स्वर्भानुरश्वो स्वपतिः Second shwa is not coming. There sa is coming. स्वर्भानुस्वरो स्वपतिः. You are saying swapati. Swa no shakara it should come. Swarbhanurashvoshva. Both ashvoshva. Then both shakara should come. स्वर्भानुरश्वो स्वपतिः. Sa is coming. Sha is not coming. स्वर्भानुरश्वो स्वपतिः. Second sha is not coming. स्वर्भानुरश्वो स्वपतिः. Now it is coming closer. Vrishaparvajakasthatha. वृषपर्वाजकस्तथा. अश्वग्रीवश्च सूक्ष्मश्च अश्वग्रीवश्च सूक्ष्मश्च. तुहुण्डश्च महाबलः तुहुण्डश्च महाबलः. इषुपादेकचक्रश्च इषुपादेकचक्रश्च. विरूपाक्षहराहरौ विरूपाक्षहराहरौ. निचन्द्रश्च निकुम्भश्च निचन्द्रश्च निकुम्भश्च. कुपटः कपटस्तथा कुपटः कपटस्तथा. शरभः शलभश्चैव शरभः शलभश्चैव. सूर्याचन्द्रमसौ तथा सूर्याचन्द्रमसौ तथा. एते ख्याता धनोर्वंशे एते ख्याता दन्तनोर्वंशे. दानवाः परिकीर्तिताः दानवाः परिकीर्तिताः. तेषां प्रथमजो राजा विप्रचित्तिर्महायशाः. शम्बरो नमुचिश्चैव उलोमा चेति विश्रुतः. असिलोमा च केशी च दुर्जयश्चैव दानवः. अयशिरा अश्वशिरा अश्वशङ्कुश्च वीर्यवान्. तथा गगनमूर्धा च वेगवान् केतुमांश्च सः. स्वर्भानुरश्वोऽश्वपतिः. वृषपर्वाजकस्तथा. अश्वग्रीवश्च सूक्ष्मश्च. तुहुण्डश्च महाबलः. इषुपादेकचक्रश्च. विरूपाक्षहराहरौ. निचन्द्रश्च निकुम्भश्च. कुपुटः कपटस्तथा. शरभः शलभश्चैव. सूर्याचन्द्रमसौ तथा. एते ख्याता धनोर्वंशे. दानवाः परिकीर्तिताः. So when we started in that verse 12, we saw those names, right? Aditi, Diti, Danu. So Aditi's sons we saw. Then we saw Diti, and now this paragraph is Danu's sons. Okay. See in verse number 12, that line is there, no? The daughters. Aditi, Diti, Danu. So Aditi's we saw, there are 12, those Surya's names. Then Diti, only one. And this, now it is coming, O descendant of Bharata race, Danu had 34 sons. So now that list is coming. So the connection from which verse we are coming, how? Okay. So eldest of them was the famous king Viprachitti. The others were Sambara, Namuchi, Puloma, Asiloma, Keshi, Durjaya, Ayashiras, Ashvashiras, Ashvashanku, Ashvashanku, where did it go? Ashvashanku, and then Gagana Murdha, Vegavan, Ketuman, Swarbhanu, Ashva, Ashvapati, Vrishaparva, Ajaka, Ashvagriva, Sukshma, Tuhunda, Ekapada, Ekachakra, Virupaksha, Hara, Ahara, Nichandra, Nikumbha, Kupata, Kapata, Sharabha, Shalabha, Surya, and Chandrama. These are the 34 names of Danu.
the third daughter. Son. Okay. Marichi had one son, Kashyapa, but 13 daughters. Out of 13 daughters, third daughters now we have taken account. Probably all other daughters would also come eventually. Let us see. तेषां प्रथमजो राजा विप्रचित्तिर्महायशाः शम्बरो न मुचिश्चैव कुलोमा चेति विश्रुतः असिलोमा च केशी च दुर्जयश्चैव दानवः अयशिरा अश्वशिरा अश्वशङ्कुश्च वीर्यवान् तथा गगनमूर्धा च वेगवान् केतुमांश्च सः स्वर्भानुरश्वोऽश्वपतिः वृषपर्वाजकस्तथा अश्वग्रीवश्च सूक्ष्मश्च तुहुण्डश्च महाबलः इषुपादेकचक्रश्च विरूपाक्षहराहरौ निचन्द्रश्च निकुम्भश्च कुपटः कपटस्तथा शरभः शलभश्चैव सूर्याचन्द्रमसौ तथा एते ख्याता धनोर्वंशे दानवाः परिकीर्तिताः अन्यौ च खलु देवानाम् अन्यौ तु खलु देवानां सूर्याचन्द्रमसौ स्मृतौ सूर्याचन्द्रमसौ स्मृतौ अन्यौ दानवमुख्यानाम् अन्यौ दानवमुख्यानां सूर्याचन्द्रमसौ तथा सूर्याचन्द्रमसौ तथा इमे च वंशाः प्रथिताः इमे च वंशाः प्रथिताः सत्त्ववन्तो महाबलाः सत्त्ववन्तो महाबलाः धनुपुत्रा महाराज धनुपुत्रा महाराज दशदानववंशजाः दशदानववंशजाः एकाक्षमृतपावीरः एकाक्षो मृतपावीरः प्रलम्बनकरावपि प्रलम्बनरकावपि it is given रकावपि प्रलम्बनरकावपि प्रलम्बनरकावपि Do one more and that would be the last verse for you. Vatapi Shatrutapanah वातापि शत्रुतपनः Shathashchaiva Mahasuraha षठश्चैव महासुरः Gavishthascha Vanayushcha गविष्ठश्च वनायुश्च दीर्घजिह्वश्च दानवः दीर्घजिह्वश्च दानवः अन्यौ तु खलु देवानां सूर्याचन्द्रमसौ स्मृतौ अन्यौ दानवमुख्यानां सूर्याचन्द्रमसौ तथा इमे च वंशाः प्रथिताः सत्त्ववन्तो महाबलाः धनुपुत्रा महाराज दशदानववंशजाः एकाक्षो मृतपावीरः प्रलम्बनरकावपि वातपि शत्रुतपनः षठश्चैव महासुरः गविष्ठश्च वनायुश्च दीर्घजिह्वश्च दानवः. These were well-known sons of Dhanu. Surya and Chandrama, the sun and the moon of the celestials, were other persons and they were not the sons of Dhanu. Besides the above, there were 10 more powerful and great sons of Dhanu, namely Ekaksha, heroic Mritapa, Pralamba, Naraka, Vatapi, Shatrutapana, and the great Asuras Shatha, Gavishtha, Vanayu, and Danava, named Dirghajivha. Anyau tu khalu devanam Surya Chandramasau smrutau Anyau Danava Mukhyanam Surya Chandramasau tatha Ime cha vamshah prathitaha Sattvavanto Mahabalaha Dhanuputra Maharaja Dashadanava Vamshajaha
एकाक्षो मृतपावीरः प्रलम्बनरकावपि वातापि शत्रुतपनः शठश्चैव महासुरः गविष्ठश्च वनायुश्च दीर्घजिह्वश्च दानवः. Next and Radha Krishnan ji. असङ्ख्येया स्मृतास्तेषाम् असङ्ख्येया स्मृतास्तेषाम् पुत्राः पौत्राश्च भारत पुत्राः पौत्राश्च भारत सिंहिका सुषुवे पुत्रम् सिंहिका सुषुवे पुत्रम् राहुं चन्द्रार्कमर्दनम् राहुं चन्द्रार्कमर्दनम् असङ्ख्येया स्मृतास्तेषां पुत्राः पौत्राश्च भारत सिंहिका सुषुवे पुत्रं राहुं चन्द्रार्कमर्दनम् O descendant of the Bharata race, the sons and grandsons of the above were numberless. Simhika gave birth to a son called Rahu, the persecutor of the sun and the moon. Asankhyeya smrutastesham putra pautrascha bharata simhika sushuve putram rahum chandrarka mardanam suchandram chandrahartaram सुचन्द्रं चन्द्रहर्तारम् तथा चन्द्रप्रमर्दनम् तथा चन्द्रप्रमर्दनम् क्रूरस्वभावं क्रूरायाः क्रूरस्वभावं क्रूरायाः पुत्रपौत्रमनन्तकम् पुत्रपौत्रमनन्तकम् सुचन्द्रं चन्द्रहर्तारं तथा चन्द्रप्रमर्दनम् क्रूरस्वभावं क्रूरायाः पुत्रपौत्रमनन्तकम्. And she gave birth to 3 others, namely Suchandra, Chandraharta and Chandrapramardana. The numberless progeny of Krura was much wicked as she herself was. Suchandra Chandrahartaram Tatha Chandrapramardanam Krurasvabhavam Krurayaha Putra Pautramanantakam Ganakrodhavasho Nama गणक्रोधवशो नाम क्रूरकर्मारिमर्दनः धनायुषः पुनः पुत्राः द्वारोऽसुरपुङ्गवाः चत्वारोऽसुरपुङ्गवाः गणक्रोधवशो नाम क्रूरकर्मारिमर्दनः धनायुष पुनः पुत्राः चत्वारोऽसुरपुङ्गवाः. Their race was wrathful of crooked deeds and the persecutors of foes. Danayu had 4 sons, the best among asuras. Ganah Krodhavasho Nama Krura Karmari Mardanaha Danayushah Punah Putraha Chatvaro Surapungavaha Viksharo Bala Viraucha विक्षरो बलवीरौ च वृत्रश्चैव महासुरः वृत्रश्चैव महासुरः कालायाः प्रथिताः पुत्राः कालायाः प्रतिताः पुत्राः कालकल्पाप्रहारिणः कालकल्पाप्रहारिणः विक्षरो बलवीरौ च वृत्रश्चैव महासुरः कालायाः प्रतिताः पुत्राः कालकल्पाप्रहारिणः. Vikshara, Bala, Veera and the Asura Vritra. The sons of Kala were like Yama himself, all the slayers of their enemies. So if you see in that 12th verse, that Aditi, Diti, Danu, Kala, so that Kala. Then Danayu Simhika we already saw.
So the first line, all the children are now covered. So 12th verse, first line. Okay. विक्षरो बलवीरौ च वृत्रश्चैव महासुरः कालायाः प्रथिताः पुत्राः कालकल्पा प्रहारिणः. Kala is the mother and her sons are Kalakalpa Praharina. So like that to remember. They were all like Yama, they were slayers. So according to their names, they had children, so we can correlate. Pravikhyata Mahavirya. प्रविख्याता महावीर्या दानवेषु परन्तपाः. दानवेषु परन्तपाः विनाशनश्च क्रोधश्च. विनाशनश्च क्रोधश्च क्रोधहन्ता तथैव च. क्रोधहन्ता तथैव च प्रविख्याता महावीर्या दानवेषु परन्तपाः विनाशनश्च क्रोधश्च क्रोधहन्ता तथैव च. They were greatly famous and powerful amongst the Danavas and were great oppressors of their enemies. Pravikhyata Mahavirya Danaveshu Parantapaha Vinashanascha Krodhascha Krodhahanta Tathaiva Cha Krodhashatrustathaivaanye. क्रोधशत्रुस्तथैवान्ये कालकेया इति श्रुताः. कालकेया इति श्रुताः असुराणामुपाध्यायः. असुराणामुपाध्यायः शुक्रस्तृषिसुतोऽभवत्. शुक्रस्तृषिसुदोऽभवत् क्रोधशत्रुस्तथैवान्ये कालकेया इति श्रुताः असुराणामुपाध्यायः शुक्रस्तृषिसुदोऽभवत्. They were Vinashana, Krodha, where it is? Krodha, Krodhahanta and Krodhashatru. These were the sons of Kala. As it is heard, there were also many others among the sons of Kala. Shukra, the son of a Rishi, was great preceptor of all the Asuras. क्रोधशत्रुस्तथैवान्ये कालकेया इति श्रुताः असुराणामुपाध्यायः शुक्रस्तृषिसुतोऽभवत् ख्याताश्चोषनसः पुत्राः. ख्याताश्चोषनसः पुत्राः चत्वारोऽसुरयाजकाः. चत्वारोऽसुरयाजकाः त्वष्टाधरस्तथा त्रिश्च. त्वष्टाधरस्तथा चिश्च त्रिश्च तथा त्रि. त्वष्टाधरस्तथा त्रिश्च अत्रिश्च तथा त्रिश्च. त्वष्टाधरस्तथा त्रिश्च द्वावन्यौ रौद्रकर्मिणौ. द्वावन्यौ रौद्रकर्मिणौ Ushanasa is the word. So, ख्याताश्चोषनसः पुत्राः चत्वारोऽसुरयाजकाः त्वष्टाधरस्तथा त्रिश्च द्वावन्यौ रौद्रकर्मिणौ. The illustrious Shukra had 4 sons who were also preceptors of Asuras. Their names were Tvashtadhara and Atri, and 2 others of fearful deeds.
ख्याताश्चोशनसः पुत्राः चत्वारो याजकाः त्वष्टाधरस्तथा त्रिश्च द्वावन्यौ रौद्रकर्मिणौ तेजसा सूर्यसङ्काशाः तेजसा सूर्यसङ्काशाः ब्रह्मलोकपरायणाः ब्रह्मलोकपरायणाः इत्येष वंशप्रभवः इत्येष वंशप्रभवः कथितस्तेतरस्विनाम् कथितस्तेतरस्विनाम् असुराणाम् सुराणाम् च असुराणां सुराणां च पुराणे संश्रुतो मया पुराणे संश्रुतो मया एतेषा यदपत्यन्तो एतेषा एते इति यदा एतेषा यदपत्यन्तु न शक्यन्तदशेषतः न शक्यन्तदशेषतः सङ्ख्यातुम् महीपाल प्रसङ्ख्यातुं महीपाल गुणभूतमनन्तकम् गुणभूतमनन्तकं तेजसा सूर्यसङ्काशाः ब्रह्मलोकपरायणाः इत्येष वंशप्रभवः कथितस्तेतरस्विनाम् असुराणां गुराणां च सुराणाम् अस्- असुराणां सुराणाम् असुराणां च पुराणे संश्रुतो मया इत्येषा इत्येषा एतेषा एतेषां यदपत्यन्तु न शक्यन्तदशेषतः प्रसङ्ख्यातुं महीपाल गुणभूतमनन्तकम् They were as effulgent as the sun himself. They were always engaged in acquiring the regions of Brahma. Thus have I narrated to you, as I heard them from the Purana, the accounts of the progeny of the Devas and the Danavas of great strength and power. The sons and grandsons of these Devas and Danavas were so numberless that I am incapable of counting them. तेजसा सूर्यसङ्काशाः ब्रह्मलोकपरायणाः इत्येष वंशप्रभवः कथितस्तेतरस्विनाम् सुराणाम् सुराणाम् च पुराणे संश्रुतो मया एतेषा यदपत्यन्तु न शक्यन्तदशेषतः प्रसङ्ख्यातुम् महीपाल गुणभूतमनन्तकम् तार्क्ष्यश्चारिष्टनेमिश्च ताक्ष्यश्चारिष्टनेमिश्च तथैव गरुडारुणौ तथैव गरुडारुणौ आरुणिर्वारुणिश्चैव आरुणिर्वारुणिश्चैव वैनतेयाः प्रकीर्तिताः वैनतेयाः प्रकीर्तिताः देशोऽनन्तो वासुकिश्च तेषोऽनन्दो वासुकिश्च शेषो शेषोऽनन्दो वासुकिश्च तक्षकश्च भुजङ्गमः तक्षकश्च भुजङ्गमः ताक्ष्यश्चारिष्टनेमिश्च तथैव गरुडारुणौ आरुणिर्वारुणिश्चैव वैनतेयाः प्रकीर्तिताः शेषो नन्दो वासुकिश्च तक्षकश्च भुजङ्गमः. Thank you, Radha Krishnanji. O protector of the world, the Tarksha, Arishtanemi, Garuda, Aruna, Aruni, and Varuni were known to be the sons of Vinata, Shesha of Ananta, Vasuki, Takshaka. Tarkshashcharishtanemischa tathaiva Garuda Arunau Arunirvarunischaiva
वैनतेयाः प्रकीर्तिताः शेषोऽनन्तो वासुकिश्च तक्षकश्च भुजङ्गमः गायत्री मा कूर्मश्च कुलिकश्चैव कूर्मश्च कुलिकश्चैव काद्रवेयाः प्रकीर्तिताः कात्रवेयाः प्रकीर्तिताया ताः ताया is not the प्रकीर्तिताः no या तायाः प्रकीर्तिताः भीमसेनोग्रसेनौ च भीमसेनो ग्रसेनौ च सुपर्णो वरुणस्तथा सुपर्णो वरुणस्तथा कूर्मश्च कुलिकश्चैव कात्रवेयः प्रकीर्तिताः भीमसेनो ग्रसेनौ च सुपर्णो वरुणस्तथा Kurma and Kulika are known to be the sons of Kadru. Bhimasena, Ugrasena, Suparna, Varuna, I'll read the further, Gopati, Dhrutarashtra, Suryavarcha, Satyavarcha, Arkaparna, Prayuta, Bhima, and Chitraratha, all greatly famous, learned, and self-controlled. Then, O king, was the Shalishira, then 14th is the least Parjanya, the 15th Kali, and the 16th Narada. These Devagandharvas were known to be the sons of Muni. Okay, I just read so that we complete that sentence because it was staying half over there. Kurmascha kulikashchaiva kadraveyaः prakirtitaः Bhimaseno grasenau cha suparno varunastatha. Next, Gopatir Dhrutarashtrascha गोपति धृतराष्ट्रश्च Suryavarchascha Saptamaha सूर्यवर्षाश्च सप्तमः Satyavagarkaparnascha सत्यवागर्धपर्णश्च Prayutaschapi Vishrutah प्रयुतश्चापि विश्रुतः गोपतिधृतराष्ट्रश्च सूर्यवर्चाश्च सप्तमः Vagarka Vagarka सप्तवागर्कपर्णाश्च प्रयुतश्च सप्तवागर्कपर्णश्च प्रयुतश्च विश्रुतः गोपतिर्धृतराष्ट्रश्च सूर्यवर्चाश्च सप्तमः सत्यवागर्कपर्णश्च प्रयुतश्चापि विश्रुतः भीमश्चित्ररथश्चैव भीमश्चित्ररथैश्चैव विख्यातः सर्वविद्वशी विख्यातः सर्वविद्वंसी तथा शालिशिरा राजन् तथा शालिशिरा राजन् पर्जन्यश्च चतुर्दशः पर्जन्यश्च चतुर्दशः भीमश्चित्ररथाश्चैव विख्यातः सर्वविद्वशी तथा शालिशिरा राजन् पर्जन्यश्च चतुर्दशः भीमश्चित्ररथश्चैव विख्यातः सर्वविद्वशी तथा शालिशिरा राजन् पर्जन्यश्च चतुर्दशः कलिः पञ्चदशस्तेषाम् कलिः पञ्चदशस्तेषाम्
नारदश्चैव षोडशः नारदश्चैव षोडशः इत्येते देवगन्धर्वाः इत्येते देवगन्धर्वाः मौनेयाः परिकीर्तिताः मौनेयाः परिकीर्तिताः कलिः पञ्चदशस्तेषां नारदश्चैव षोडशः इत्येते देवा गन्धर्वाः मौनेयाः परिकीर्तिताः कलिः पञ्चदशस्तेषां नारदश्चैव षोडशः इत्येते देवगन्धर्वाः मौनेयाः परिकीर्तिताः अथ प्रभूतान्यन्यानि अथ प्रभूतान्यन्यानि कीर्तयिष्यामि भारत कीर्तयिष्यामि भारत अनवद्यां मनुं वंशाम् अनवद्यां मनुं वंशाम् सुरां मार्गणप्रियाम् असुरां मार्गणप्रियाम् अथ प्रभूतान्यन्यानि कीर्तयिष्यामि भारत अनवन्त्यां मनुं वंशाम् असुरां मार्गणप्रियाम् O descendant of Bharataris, I shall now mention many others. Anavadhya, Manu, Vamsha, Asura, Margapriya, Arupa, Subhaga, and Bhasi were the daughters of Pradha, Siddha, Purna, Barhi, and famous Purnayuk. Brahmachari, Ratiguna, and Suparna, Vishwavasu, Bhanu, and Suchandra. These Devas and Gandharvas were also known to be progeny of Pradha. It is also known that lady of good fortune Pradha, through the celestial Rishi Kashyapa, brought forth the only race of Apsaras, namely Alambusha, Mishrakeshi, Vidyutaparna, Tilottama, Aruna, Rakshita, Rambha, Manorama, Keshini, Subahu, Surata, Suraja, and Supriya. These were the daughters of Pradha. And Atibahu celebrated Ha Ha Hu Hu and Tumburu. These four best of Gandharvas were also sons of Pradha. The Ambrosia, Brahmanas, the kind of Gandharvas and Apsaras were the offspring of Kapila, so is stated in the Purana. Thus have been narrated to you duly the births of all the creatures and all the Gandharvas and Apsaras, Nagas, Suparnas, Rudras, and Maruts of the kind and of the fortunate and holy Brahmanas. This history, if read or heard, extends period of life. It is sacred, it is worthy of all praises, it gives pleasure if heard. It should be always heard and recited to others in a proper frame of mind. He who properly reads in the presence of deities and Brahmanas this account of the births of noble creature obtains large progeny and good fortune and fame. He attains to the higher worlds hereafter. I thought to keep in tone, then it went on, so I thought we'll just read that meaning, what it is, and now we will go back to the verses. Okay, so here. अथ प्रभूतान्यन्यानि कीर्तयिष्यामि भारत अनवद्यां मनुं वंशाम् असुरामार्गणप्रियां. Number 47. अरूपां सुभगां भासीम् अरूपां सुभगां भासीम् इति प्राथा व्यजायत. इति प्राथा व्यजायत. सिद्धं पूर्णश्च बर्हिश्च सिद्धपूर्णश्च बर्हिश्च पूर्णायुश्च महायशाः पूर्णायुश्च महायशाः
अरूपां शुभगां भासीम् इति राधा राधा इति प्राथा व्यजायत सिद्धं पूर्णश्च वर्हिश्च पूर्णायुश्च महायशाः अरूपां सुभगां भासीम् इति प्राथा व्यजायत सिद्धं पूर्णश्च बर्हिश्च पूर्णायुश्च महायशाः ब्रह्मचारी रतिगुणः ब्रह्मचारी रतिगुणः सुपर्णश्चैव सप्तमः सुपर्णश्चैव सप्तमः विश्वावसुश्च भानुश्च विश्वावसुश्च भानुश्च चन्द्रो दशमस्तथा चन्द्रो दशमस्तथा रतिगुणः सुपर्णश्चैव सप्तमः विश्वावसु विश्वावसुश्च भानुश्च सुचन्द्रो दशमस्तथा ब्रह्मचारी रतिगुणः सुपर्णश्चैव सप्तमः विश्वावसुश्च भानुश्च सुचन्द्रो दशमस्तथा इत्येते देवगन्धर्वाः इत्येते देवगन्धर्वाः प्राधायाः परिकीर्तिताः प्रातायाः परिकीर्तिताः इमं त्वप्सरसां वंशम् इमं त्वप्सरसां वंशम् विदितं पुण्यलक्षणम् विदितं पुण्यलक्षणम् राधासूतमहाभागा राधासूतमहाभागा महाप्राणाः should come, huh? देवी देवर्षितः पुरा देवी ऋषतः पुरा देवर्षि देवी देवर्षितः पुरा अलम्बुषा मिश्रकेशी अलम्बुषा मिश्रकेशी विद्युत्पर्णातिलोत्तमा विद्युत्पर्णातिलोत्तमा इत्येते देवगन्धर्वाः प्रार्थाया परिकीर्तताः इमं त्वत्सरसां वंशम् विदितं पुण्यलक्षणम् प्रद्भासूतमहाभागाः भागा देवी देवर्षतः पुनः पुरा अलम् देवी देवर्षितः पुरा देवी देवर्षितः पुरा अलम्भुषा मिश्रकेशी विद्युत्पर्णातिलोत्तमा इत्येते देवगन्धर्वाः प्रार्थायाः परिकीर्तिताः इमं त्वप्सरसां वंशम् विदितं पुण्यलक्षणम् राधासूतमहाभागा देवी देवर्षितः पुरा अलम्बुषा मित्रकेशी विद्युत्पर्णातिलोत्तमा अरुणारक्षिता चैव अरुणारक्षिता चैव रम्भा तद्वन्मनोरमा रम्भा तद्वन्मनोरमा केशिनी च सुबाहुश्च केशिनीश्च शुभाहुश्च सुरतासुरजा तथा सुरतासुरजा तथा अरुणारक्षिता चैव रम्भा तत्त्वन्मनोरमा केशिनी च सुबाहुश्च सुरतासुरजा तथा
अरुणारक्षिता चैव रम्भा तद्वन्मनोरमा केशिनी च सुबाहुश्च सुरतासुरजा तथा सुप्रिया चातिबाहुश्च सुप्रिया झाति बाहुश्च विख्यातौ च हा हा हूः विख्यातौ च हा हा हू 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 तुम्बुरुश्चेति चत्वारः तुम्बुरुश्चेति चत्वारः स्मृता गन्धर्वसप्तमाः मृता गन्धर्वसत्तमाः सुप्रिया चाति बाहुश्च विख्यातौ च हा हा हू हूः तुम्बुरु हा हा हू there is one visarga is there no so hoo hoo तुम्बुरुश्चेति चत्वारः तुम्बुरुश्चेति चत्वारः स्मृता गन्धर्वसत्तमाः सुप्रिया चातिबाहुश्च विख्यातौ च हा हा हू so that हू first हू first who second who and second who's visarga so who like he so who so who it will be three who's okay what is the swara that is the visarga तुम्बुरुश्चेति चत्वारः स्मृता गन्धर्वसप्तमाः अमृतं ब्राह्मणा गावः अमृतं ब्राह्मणा गावः गन्धर्वाप्सरसस्तथा गन्धर्वाप्सरसास्तथा गन्धर्वाप्सरसस्तथा गन्धर्वाप्सरसास्तथा सरसस्तथा गन्धर्वाप्सरसस्तथा गन्धर्वाप्सरसस्तथा अपत्यं कपिलायास्तु अपत्यं कपिलायास्तु प्राणे परिकीर्तितम् पुराणे परिकीर्तितम् अमृतं ब्राह्मण गावः गन्धर्वा अप्सरस्तथा अपत्यं कपिलायास्तु पुराणे परिकीर्तितम् अमृतं ब्राह्मणा गावः गन्धर्वाप्सरसस्तथा अपत्यं कपिलायास्तु पुराणे परिकीर्तितम् इति मे सर्वभूतानाम् इति ते सर्वभूतानां इति मे करेक्ट इति ते सर्वभूतानाम् इति ते सर्वभूतानां सम्भवः कथितो मया सम्भवः कथितो मया यथावत् सम्परिख्यातः यथावत् सम्परिख्यातः गन्धर्वाप्सरसां तथा गन्धर्वाप्सरसां तथा इति ते सर्वभूतानां सम्भवः कथितो मया यथावत् सम्परिख्यातः गन्धर्वाप्सरसां तथा इति ते सर्वभूतानां सम्भवः कथितो मया यथावत् परिसङ्ख्यातः गन्धर्वाप्सरसां तथा भुजङ्गानां सुपर्णानां भुजङ्गानां सुपर्णानां
रुद्राणां मरुतां तथा रुद्राणां मरुतां तथा गवां च ब्राह्मणानां च गवां च ब्राह्मणानां च श्रीमतां पुण्यकर्मणाम् श्रीमतां पुण्यकर्मणां भुजङ्गानां सुपर्णां रुद्राणां मरुतां पर्णानां भुजङ्गानां सुपर्णानां रुद्राणां मरुतां तथा गवां च ब्राह्मणानां च श्रीमतां पुण्यकर्मणां गवां च ब्राह्मणानां च गवां च ब्राह्मणानां च श्रीमतां पुण्यकर्मणां भुजङ्गानां सुपर्णानां रुद्राणां मरुतां तथा गवां च ब्राह्मणानां च श्रीमतां पुण्यकर्मणाम् आयुष्यश्चैव पुण्यश्च आयुष्यश्चैव पुण्यश्च धन्यश्रुतिसुखावहः धन्यः श्रुतिसुखावहः श्रोतव्यश्चैव सततम् श्रोतव्यश्चैव सततम् श्राव्यश्चैवानसूयता श्राव्यश्चैवानसूयता आयुष्यश्चैव पुण्यश्च आयुषश्चैव आयुष्यश्चैव पुण्यश्च धन्यश्रुति श्रुतिसुखावह श्रोतव्यश्चैव सततम् श्राव्यश्चैवानसूयता आयुष्यश्चैव पुण्यश्च धन्यश्रुतिसुखावहः श्रोतव्यश्चैव सततम् श्राव्यश्चैवानसूयता इमं तु वंशं नियमेन यः पठेत् इयं तु वंशं नियमेन यः पठेत् महात्मना ब्राह्मणदेवसन्निधौ महात्मनः ब्राह्मणदेवसन्निधौ धौ महाप्राणाम सन्निधौ अपत्यलाभं लभते च पुष्कलम् अपत्यलाभं लभते स पुष्कलम् श्रियं यशः प्रेत्य च शोभनां गतिम् श्रियै यशः प्रेत्य च शोभनां गतिम् इमं तु वंशनियमेन यः पठेत् महात्मनः ब्राह्मण देव सन्निधौ अपत्यलाभं लभते स पुष्कलम् श्रियं यशः प्रेत्य च शोभनां गतिम् Thank you, Katrima. इमं तु वंशं नियमेन यः पठेत् महात्मना ब्राह्मणदेवसन्निधौ अपत्यलाभं लभते च पुष्कलम् श्रियं यशः प्रेत्य च शोभनां गतिम्. Shri Krishna Arpanamastu. With his immense grace, we have completed this chapter. And see this chapter which is telling all the progenies. Just by reading that, there is a Phalashruti giving that Apatyalabham Pushkalam. Pushkalam is very much, lot of Apatya. Progeny will be high. Shriya is lot of wealth. Yasha is lot of success. And Pretyacha Shobhanam Gati. And you will evolve to higher easily. So just by reading this chapter, one gets so many benefits. So I think we'll pause over here for today. Next week we'll continue. We are so blessed. I joined late, sorry. I heard some guest. No problem. Next week come on time, no problem. Sometimes guests will also be there. Lucky for me, my mother-in-law is over here, but if anybody knocks the house, if I am alone, I'll only have to go.
And so yesterday I had locked myself inside when she was away and I didn't open the Good. door for anybody when the class is happening. So it's not possible otherwise to entertain. Basically, the guest is my son and daughter-in-law. So I have to spend some little time with them, right? So let's end today's session. Let's meet next Sunday. Thank you. Thank you. Thank you. Thank you. Very blessed. Yeah. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम् श्रीकृष्णार्पणमस्तु everyone. Thank you for joining. Thank you. Thank you. Thank you. Thank you. Thank you.